यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिल जगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिल जगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिल जगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिल जगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिल जगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिल जगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिल जगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिल जगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिल जगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिल जगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिल जगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिल जगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिल जगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिल जगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिल जगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिल जगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिल जगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो। ब्रह्माहरस्य न हि वक्तु बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवाननन्तो ब्रह्माहरस्य न हि वक्तु बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवाननन्तो ब्रह्माहरस्य न हि वक्तु बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवाननन्तो ब्रह्माहरस्य न हि वक्तु बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवाननन्तो ब्रह्माहरस्य न हि वक्तु बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवाननन्तो ब्रह्माहरस्य न हि वक्तु बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवाननन्तो ब्रह्माहरस्य न हि वक्तु बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवाननन्तो ब्रह्माहरस्य न हि वक्तु बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवाननन्तो ब्रह्माहरस्य न हि वक्तु बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवाननन्तो ब्रह्माहरस्य न हि वक्तु बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवाननन्तो ब्रह्माहरस्य न हि वक्तु बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवाननन्तो ब्रह्माहरस्य न हि वक्तु बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवाननन्तो ब्रह्माहरस्य न हि वक्तु बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवाननन्तो ब्रह्माहरस्य न हि वक्तु बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवाननन्तो ब्रह्माहरस्य न हि वक्तु बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवाननन्तो ब्रह्माहरस्य न हि वक्तु बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवाननन्तो ब्रह्माहरस्य न हि वक्तु बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवाननन्तो ब्रह्माहरस्य न हि वक्तु बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति। यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तु बलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभमस्य मतिं करोति।